Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniyam, Dashakam 46, Shloka 10. Dhrita Tattva Dhiyam, Dhrita Tattva Dhiyam, Dhrita Tattva Dhiyam, Tada Kshanam, Tada Kshanam, Tada Kshanam, Dhrita Tattva Dhiyam, Tada Kshanam, Dhrita Tattva Dhiyam, Tada Kshanam, Dhrita Tattva Dhiyam, Tada Kshanam. जननीं तां प्रणयेन मोहयन् जननीं तां प्रणयेन मोहयन् धृततत्त्वधियं तदाक्षणं जननीं तां प्रणयेन मोहयन् धृततत्त्वधियं तदाक्षणं जननीं तां प्रणयेन मोहयन् धृततत्त्वधियं तदाक्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिश इति उपासजन् स्तनमम्बदिशेत्युपासजन् भगवन् अद्भुतबाल पाहि माम् भगवन्नद्भुतबाल पाहि माम् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् धृततत्त्वधियं तदाक्षणं जननीं त्वां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् धृततत्त्वधियं तदाक्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् धृततत्त्वधियं तदाक्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् धृततत्त्वधियं तदाक्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् धृततत्त्वधियं तदाक्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् धृततत्त्वधियं तदाक्षणं
जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम्।